इयम् आकाशवाणी। सम्प्रति वार्ता श्रूयन्ताम्। प्रवाचकः परमानन्द झा। प्रथमं मुख्य वार्ताः। प्रधानमन्त्री श्री नरेन्द्र मोदी गतसायं सुरक्षा सम्बद्धायाः मन्त्रिमण्डलीय समितेः महत्वाधायि उपवेशनम् अध्यक्षितवान्। श्रीमोदिना दिव्यांगेभ्यः समायोज्यास् ओलम्पिक क्रीडास् भागं ग्रहीष्यद्भिः भारतीय क्रीडकैः सार्धं संवादः कृतः। केन्द्रेण उत्तरपूर्वीय राज्येष् स्वास्थ्य सम्बन्धि मूलभूत संरचनानां विकासाय गतदिने 13 अर्बुदाधिक रूप्यकाणाम् आर्थिक साहाय्य पुटकम् उद्घोषितम्। अपि च पाकिस्ताने अल्पसंख्यक समुदायानां सांस्कृतिकेष् रिक्थेष् निरन्तरं जायमानानि आक्रमणानि अभिलक्ष्य भारतेन इस्लामाबादः कट्वालोचितः। प्रियाः श्रोतारः, देशे कोविड महामारी संकटं इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड मसूरणम् अवश्यं स्वीकुर्वन्तु, असावधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखावरणं धारयन्तु, सामाजिक दूरतां पालयन्तु, पाणिपादं च यथासमयं क्षालयन्तु, औषधम् अपि सावधानता अपि। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री श्री नरेन्द्र मोदी गतसायं सुरक्षा सम्बद्धायाः मन्त्रिमण्डलीय समितेः महत्वाधायि उपवेशनम् अध्यक्षितवान्। शासकीय सूत्रैर्ज्ञापितं यत् मन्त्रणोपवेशने अफगानिस्तानस्य सद्यस्थितिम् अधिकृत्य विमर्शो जातः। उपवेशने रक्षामन्त्री, गृहमन्त्री, वित्तमन्त्री, प्रधानमन्त्रिणः प्रधानसचिवः, राष्ट्रिय सुरक्षा परामर्शदः, मन्त्रिपरिषत् सचिवः, विदेश सचिवश्च उपातिष्ठन्त। अत्रान्तरे अफगानिस्ताने अकस्मात् परिवृत्तां स्थितिम् आलक्ष्य भारतेन C-17 ग्लोब मास्टर इति वायुसैन्य विमान द्वारा काबुलस्थात् स्वीय दूतावासात् भारतीयो राजदूतः अन्ये कर्मचारिणश्च गतदिने प्रत्यावर्तिताः। विदेश मन्त्रालयः स्पष्टम् अकरोत् यत् भारतीय प्रशासनम् अफगानिस्तानस्थानां समेषां भारतीय नागरिकाणां ससुरक्षं प्रत्यावर्तनार्थं प्रतिबद्धमस्ति। विदेशमन्त्री एस जयशंकरः गतदिवसे फ्रांसस्य विदेशमन्त्रिणा ज्यावेस लिन्द्रा महाशयेन साकं अफगानिस्तानस्य स्थितिम् अधिकृत्य चर्चाम् अकरोत्। सः अवदत् यत् भारत फ्रांस देशौ संयुक्त राष्ट्र सुरक्षा परिषदि स्वीयं सहयोगं यथावदनुवर्तयिष्यतः। डॉ जयशंकरेण काबुलात् 21 भारतीय नागरिकाणां ससुरक्षं पेरिस नगरं प्रति प्रापणाय फ्रांस विदेशमन्त्रिणं प्रति आभारः प्रकाशितः। अत्रान्तरे अफगानिस्ताने तालिबान गुल्मस्य अधिकारानन्तरं तत्र गम्भीरतया संकटायितान् मानवाधिकारान् अधिकृत्य चर्चायै संयुक्त राष्ट्रिया मानवाधिकार परिषद् अग्रिम सप्ताहे विशिष्टाधिवेशनमेकं समायोजयिष्यति। प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना दिव्यांगेभ्यः नातिचिरं समायोज्यास् ओलम्पिक क्रीडास् भागं ग्रहीष्यद्भिः भारतीय क्रीडकैः सह संवादः कृतः। सः अवदत् यत् ग्रामेष् सुदूरवर्तिष् क्षेत्रेष् च अनेकाः विलक्षण प्रतिभाः कथमिव विद्यन्ते इति अनेन दिव्यांग ओलम्पिक क्रीडक दलेन निदर्शितं भवति। क्रीडकानाम् आत्मविश्वासं प्रशंसता श्रीमोदिना शुभमाशंसितं प्रोक्तं च यत् दलमेतद् आगामि ओलम्पिक क्रीडास् नूतनम् इतिहासं रचयिष्यति। केन्द्रीय स्वास्थ्य परिवार कल्याण मन्त्री मनसुख मांडविया उत्तर पूर्वीय क्षेत्रेष् स्वास्थ्य सम्बन्धि मूलभूत संरचनानां विकासाय गतदिवसे 13 अर्बुदाधिक रूप्यकाणाम् आर्थिक साहाय्य पुटकम् उद्घोषितवान्। श्रीमाण्डविया उत्तर पूर्वीय राज्येष् तीव्रगत्या कोविड मसूरणस्य आवश्यकतां सबलं प्रतिपादितवान्। पाकिस्ताने अल्पसंख्यक समुदायानां सांस्कृतिक रिक्थेष् निरन्तरं जायमानानि आक्रमणानि अभिलक्ष्य भारतेन इस्लामाबादः कट्वालोचितः। लाहौरे महाराज रणजीत सिंहस्य प्रतिमा भंजनं भारतेन कट्वालोचितम् इति वार्ताः।